ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। जननीं शारदां देवीं रामकृष्णं जगद्गुरुं पादपद्मे तयोश्रित्वा प्रणमामि मुहुर्मुहुः। नमस्तेऽयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे नमः। संस्कृताय श्रूयते? हरि ओम्। हरि ओम्। आं महोदय श्रूयते। भवत्यः कथं सन्ति? कुशली अस्मि। कुशली अस्ति। अन्याः सर्वाः? देविका भगिनी भवती कथमस्ति? अहं सम्यक् न भवामि। कथं? स्वास्थ्यं सम्यक् नास्ति? आम्, किम्? स्वास्थ्यं सम्यक् नास्ति? स्वास्थ्य सम्यक् नास्ति কারণ আমার গলা বসে গেছে। কেন প্রকারেণ वदामि? मम कण्ठप्रदेशे पीडा अस्ति। मम कण्ठे पीडा अस्ति। मम कण्ठे पीडा अस्ति। मम कण्ठे पीडा अस्ति। ঠান্ডা লেগেছে কি হবে? ঠান্ডা লেগেছে শৈত্যকারণাৎ। शैत्यकारणात् मम कण्ठे पीडा अस्ति। शैत्यकारणात् कण्ठे व्यथा अस्ति। आम्। वृष्टिर्भवति भवतीनां प्रदेशे? आम्। भवतीनां प्रदेशे वृष्टिर्भवति? आम् महोदय, प्रतिदिनं वृष्टिर्भवति। प्रतिदिनं भवति। भवत्याः गृहं कुत्र अस्ति? विस्मरामि अहं किञ्चित्। मम गृहं मुर्शिदाबाद मध्ये अस्ति। जिलायाः नाम मुर्शिदाबाद, नगरस्य नाम बहरमपुर। बहरमपुरम्। आम् महोदय। सारगाछी जानाति? सारगाछी? आम् महोदय, सारगाछी मध्ये रामकृष्ण मिशन् अस्ति। रामकृष्ण मिशन् अस्ति। बहरमपुर मध्येपि एका शाखा अस्ति। बहरमपुर मध्येपि एका शाखा अस्ति वा? आम् आम्। बहु सम्यक्। अंकिता भगिनी भवती कथमस्ति? सम्यक् अस्मि महोदय। सम्यक् अस्ति। दीपान्विता भवती कथमस्ति? सम्यक् अस्मि महोदय। सम्यक्। परीक्षा कथं दत्तवती? हरि ओम्। श्रूयते वा? परीक्षा कथम् आसीत्? साधु आसीत् अथवा असाधु आसीत्? सम्यक् आसीत्। साधु आसीत्। अस्तु। अद्य मम कतमः वर्गः?
एकादशः वर्गः खलु। हरि ओम् श्रूयते? आं महोदय। मम एकादशः वर्गः खलु। आम्। परस्मिन् सप्ताहे मंगलवासरे मम अन्तिमः वर्गः भविष्यति खलु। भीषणं शनै वर्गः समापनं वर्गाः समापनं भवन्ति। वर्गाः शीघ्रं समाप्तिं यान्ति खलु। आम्, बहु शीघ्रं भवति वा? बहु शीघ्रं। मासत्रयं यावत् खलु भवतां वर्गः अस्ति। निमेषेन मासत्रयं गतवन्तः। निमेषेन मासत्रयं गतवन्तः। मासत्रयं गतम्। मासत्रयं गतम्। तर्हि वर्गं समाप्य भवत्यः सर्वाः संस्कृतधुरन्धराः भविष्यन्ति न वा? अत्र अस्माकं प्रतिष्ठाने वर्गं कृत्वा भवतीनां कोऽपि लाभः अभवत् वा? आम् महोदय। लाभः भवति खलु अस्माकं प्रतिष्ठानं कृत्वा। महान् लाभः अस्ति। बहूनि लाभानि प्राप्नोमि। बहवः लाभाः भवन्ति। बहवः लाभाः अथवा लाभान् प्राप्नोमि। यदि वयम् इतोपि आरो यदि पेताम्, यदि इतोपि वर्गान् प्राप्नुयाम् तर्हि अहं धन्यः भवेयम् अथवा भवतीनां कृते अहं धन्या भवेयम्। यदि आरो क्लास पेताम ताहले आमि धन्य होताम। खलु अयम् आशयः खलु। यदि इतोपि वर्गाः प्राप्नुयाम् तर्हि धन्या भवेयम्। यदि इतोपि वर्गान् प्राप्नुयाम् तर्हि अहं धन्या, यतः भवती अस्ति अतः धन्या भवेयम्। अहं धन्या भवेयम्। संस्कृते एकः लकारः अस्ति। स लकारः कः लकारः अस्ति? विधिलिङ्ग् लकारः। कः लकारः? विधिलिङ्ग्। स लकारः संभावनार्थे अपि तस्य व्यवहारः भवति। कस्मिन् अर्थे अपि तस्य व्यवहारः भवति? संभावनार्थे। विधिलिङ्गः संभावनार्थेपि व्यवहारः भवति। यथा वयं वदामः अद्य वृष्टिः भवेत्। अद्य वृष्टिः भवेत् नाम अद्य उचितार्थे भवेत् नास्ति। अद्य वृष्टिः भवितुम् अर्हति। ज्ञातवती? आम् महोदय। अत्र संभावनार्थे अस्ति। अद्य अहं विद्यालयं गच्छेयम् अर्थात आमी आज विद्यालये जेते पारी अस्मिन् अर्थे। अवगच्छन्ति सर्वाः? भगिन्यः अवगच्छन्ति खलु?
तर्हि इतोपि मम एकः वर्गः भविष्यति। तदनन्तरं किं भविष्यति? भवतीनां प्रायः एका परीक्षा भविष्यति खलु। मम वर्गे अहं प्रायः किं पाठितवान्? पाठान् पाठितवान् खलु। अहं पाठान् पाठितवान् न वा? कांश्चन पाठान् पाठितवान् खलु। परीक्षायां यदा परीक्षा भविष्यति, परीक्षायाम् अहं चिन्तयामि एकां पङ्क्तिं दास्यामि। परीक्षायाम् एकां पङ्क्तिं दास्यामि। यथा अहं यदा पाठान् पाठयामि, कथं पाठयामि? आदौ तस्य किञ्चित् वाचनं करोमि। भवत्यः तत् श्रुत्वा पुनः अनुवाचनं कुर्वन्ति खलु। अहं पठामि, तदनन्तरं भवत्यः अपि पठन्ति। हरि ओम्। तत् अनन्तरम् अहम् एकं वाक्यं पठामि। तदनन्तरम् अहं किं करोमि? एकं वाक्यं पठामि। ततः अहं लघु लघु प्रश्नान् पृच्छामि। হ্যালো, সেখান থেকে আমি ছোট ছোট করে প্রশ্ন করি। ভবত্যः उत्तरन्ति खलु। तर्हि अहं वदामि भवत्यः उत्तरन्ति। अस्मिन् तत्र परीक्षायाम् अहं किं करोमि? एकां पङ्क्तिं दास्यामि। तां पङ्क्तिं पठित्वा भवत्यः आदौ किं करिष्यन्ति? ततः के प्रश्नाः भवितुम् अर्हन्ति तान् प्रश्नान् विलिख्य किं करिष्यन्ति? उत्तरमपि स्वयं दास्यन्ति। ज्ञातवती न वा? चिन्तयन्तु अस्माकम् एकः पाठः अस्ति। पाठस्य नाम अस्ति उपदेशः। कः पाठः? उपदेशः इति एकः पाठः अस्ति। तस्मात् पाठात् अत्र सिंहासनम् आरूढुम् अत्र अहम् इतः आरभ्य एतावत् पर्यन्तम् एकां पङ्क्तिं चिन्तयतु। अहं तत्र दत्तवान् परीक्षायाम्। एतावत् एका पङ्क्तिः तत्र परीक्षायाम् अस्ति। तत्र किं कर्तव्यं भवतीभिः? आकाङ्क्षा प्रश्नाः कर्तव्याः। यथा सिंहासनम् आरूढुं सन्नद्धं राजकुमारं वृद्धमन्त्री उपदिष्टवान्। तत्र प्रश्नः किं भवेत्? कः उपदिष्टवान्? उत्तरं प्रश्नम् अपि भवत्यः करिष्यन्ति, उत्तरमपि भवत्यः दास्यन्ति। ज्ञातवती? आदौ प्रश्नं लिखतु। कः उपदिष्टवान्? अनन्तरं लिखतु वृद्धमन्त्री उपदिष्टवान्। कम् उपदिष्टवान्? अतः वृद्धमन्त्री कम् उपदिष्टवान्? वृद्धमन्त्री राजकुमारम् उपदिष्टवान्। ज्ञातवती? अहं किं करोमि? अनेन किं भविष्यति? भवत्यः कथं ज्ञातवत्यः सन्ति? पुनः यदा भवत्यः कांश्चन छात्रान् पाठयिष्यन्ति तत्र भवतीभिः तत्र प्रश्नः करणीयः भवति। अतः तत्र प्रश्नस्य शैली कीदृशी भवेत्? प्रश्नकरणशैली कीदृशी भवेत्? प्रश्नं कर्तुं भवत्यः शक्नुवन्ति न वा इति अहं पश्यामि। ज्ञातवती? स्पष्टमस्ति?
আমি তোমাদের একটা পংক্তি দেব, ওই পংক্তির থেকে তোমরা নিজেরাই প্রশ্ন করবে এবং নিজেরাই ওটার থেকে উত্তর লিখবে, ঠিক আছে? সেখানে আমি তোমাদেরকে ওখানে প্রশ্ন দেব না, আমি জাস্ট একটা পংক্তি দেব, দিয়ে বলবো এখান থেকে যা কিছু প্রশ্ন হয় আকাঙ্ক্ষা প্রশ্নগুলি লিখে উত্তর দাও, ঠিক আছে? দেখবো তোমরা এক একটা এ থেকে এত বড় হয়তো পংক্তি থাকবে না, হয়তো 5টি বাক্যের বা 8টা বাক্যের বা 10টি বাক্যের একটা পংক্তি থাকবে। সেই পংক্তি থেকে তোমাদের সকলকে সেখান থেকে কি কি প্রশ্ন হতে পারে সেই সেই জায়গাগুলো তোমাদেরকে সকলকে কি করতে হবে, ওখানে প্রশ্ন তোমরা নিজেরা করবে, উত্তরও তোমরা লিখবে। আমি তোমাদের প্রশ্ন করার শৈলীটা, কিভাবে প্রশ্ন করতে হয়, আমি এতগুলো পাঠ পড়িয়েছি, তোমরা কি কি শিখেছো আমি সেটা একটু দেখতে চাই পরীক্ষাতে। জ্ঞাতবত্যः? आं महोदय, कस्मिन् दिवसे भवति? यदा यदा परीक्षा भविष्यति तदा तो अस्तु विज्ञप्तिः आगमिष्यति खलु। अस्तु परीक्षा यदा भविष्यति परीक्षायाम् अहम् इत्थं प्रश्नं करिष्यामि। अच्छा, ज्ञातवती? आं महोदय। हम्म, पाठ पाठदानं पुनः महोदय, किं पाठदानं कर्तव्यमस्ति? आम् आम् वदतु। एक संस्कृतमन्त्रस्य बङ्गभाषायां किं भवति अहं जानामि भवतः सकाशे पाठदानं पश्चात्। अस्तु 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 अस्तु, इदानीं पठनात् किम् परं अहं भवती वदतु, वदिष्यामि। एकस्य मन्त्रस्य अर्थं ज्ञास्यति खलु? आमाम्। असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतम गमय। शान्ति शान्ति। एतत् मन्त्रस्य अर्थः। अस्य मन्त्रस्य खलु? आम्। असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मामृतं गमय खलु? अस्य मन्त्रस्य खलु? आम्। अमृतं भवति, अमृतं गमयः भवति। अस्तु। श्रूयते खलु? पुनः परीक्षायाम् अशुद्धपदानि अपि शुद्धानि कर्तव्यानि सन्ति। ज्ञायते? आम् महोदय। पुनः पदानि शुद्धानि कर्तव्यानि, पुनः वाक्यानि अपि शुद्धानि कर्तव्यानि। आम् महोदय। पुनः किं कर्तव्यम्? पुनः तदपि दातुं शक्नोमि, वचनपरिवर्तनं। किं वचन नाम लकारपरिवर्तनं। लङ् लकारे अस्ति, लङ् लकारात् किं कर्तव्यं? लोट् लकारः कर्तव्यः। तदपि भवितुम् अर्हन्ति खलु? एवं भवितुम् अर्हति।
एतत् बहु सम्यक् पठतु आम्। अत्र तत्र पङ्क्तिमहं यान् पाठान् पाठितवान् ततः एव पङ्क्तिः भविष्यति। ज्ञातवती? आम्। एतत् पाठं किं प्रश्नपत्रे भविष्यति? एष उपदेशः, एष पाठः। यत्रतः वयं प्रश्नः कुर्मः तत् पाठम्। यत्र भवत्यः यं पाठम् आश्रित्य भवत्यः प्रश्नान् करिष्यन्ति, उत्तरं च दास्यन्ति, सः पाठः तत्रैव परीक्षायां भविष्यति। ज्ञातवती? आम्। किं लकारस्य परिवर्तनं करिष्यामि परीक्षायां? लट् लकारात् लङ् लकारस्य परिवर्तनं भवितुमर्हति। लङ् लकारात् लोट् लकारस्य। लिखितरूपेण परीक्षां भविष्यति। लिखितरूपेण परीक्षा तु भवतां यदा भवतीनां यदा प्रारम्भिकसंस्कृतं वर्गः यदा आसीत् तदा परीक्षा आसीत् न वा? आम्, आसीत्। तत्र परीक्षा कीदृशी आसीत्? लिखितपरीक्षा उत मौखिकी परीक्षा? लिखितपरीक्षा अपि अस्ति, मौखिकपरीक्षा अपि अस्ति। तर्हि अस्मिन् पर्याये तथैव स्यात्। तर्हि अस्मिन् पर्याये अपि तथैव स्यात्, लिखितपरीक्षा मौखिकीपरीक्षा च। अस्तु अस्तु। प्रारम्भिकसंस्कृतवर्गे भवतीनां कति सहपाठिनः आसन्? बहु सहपाठिनः आसन्, परन्तु सर्वे समापनं न अकुर्वन्। सर्वे न समापितवन्तः वा? आम्। प्रायः कति आसन्? प्रायः 6-7। आहत्य प्रायः 15 छात्राः आसन् वा? 15 सहपाठिनः आसन् वा? आमाम्। सम्यक्। केचन मध्यमार्गमेव गतवन्तः। अहं, सुपर्णा महोदय, तुहिन महोदय, त्रय। सम्यक्। तर्हि वयम् अद्यापि एकं पाठं पठामः। पाठस्य नाम अस्ति उपदेशः। कः पाठः? उपदेशः। पाठस्य नाम उपदेशः। उपदेशः इति किं कारान्तः शब्दः? अकारान्तः शब्दः। अकारान्तः शब्दः। किं लिङ्गम्? पुंलिङ्गम्। पुल्लिङ्गम्। किं वचनम्? एकवचनम्। एकवचनम्। रूपाणि कथम्? उपदेशः, उपदेशौ, उपदेशः, उपदेशम्, उपदेशौ, उपदेशन्,
उपदेशेन उपदेशान् उपदेशाभ्याम् उपदेशैः उपदेशाय उपदेशाभ्याम् उपदेशेभ्यः उपदेशात् उपदेशाभ्याम् उपदेशेभ्यः उपदेशस्य उपदेशयोः उपदेशाणाम् उपदेशे उपदेशयोः उपदेशेषु हे उपदेश हे उपदेशौ हे उपदेशः। बहु सम्यक्, उत्तमम्। अद्य महाराजः एकस्य बालकस्य यूट्यूब् लिंक् प्रेषितवान्। च बालकः विष्णुसहस्रनाम्नः स्तोत्रस्य पाठं करोति। विष्णुसहस्रनाम इति स्तोत्रस्य पाठं करोति। भवत्यः श्रुतवत्यः? श्रुतवती भवती। अन्याः? न महोदय, पश्चात् तस्य बालकस्य उच्चारणं कीदृशमस्ति? बहु सम्यक् अस्ति न वा? तस्य बालकस्य उच्चारणं बहु सुन्दरमस्ति। अस्माभिः सर्वैः अपि संस्कृतज्ञैः तथैव उच्चारणं कर्तव्यं संस्कृतस्य। अतः भवत्यः अपि चेष्टन्तां तथैव उच्चारणं कर्तुं। यथा संस्कृतं ज्ञातुं संस्कृतशास्त्राणां ज्ञानम् आवश्यकमस्ति, तथैव संस्कृत साधु उच्चारणमपि आवश्यकमस्ति। संस्कृते साधूच्चारणमपि आवश्यकम्। अतः भवत्यः अपि यथेच्छं यथाशक्ति चेष्टन्ताम्। मम उच्चारणं कथम् इतोपि सुन्दरं भवेत् तदर्थं चेष्टां कुर्वन्तु। श्रूयते? महोदय। साधु। तर्हि पाठस्य नाम अस्ति उपदेशः। अहं पठामि, भवत्यः ध्यानेन शृण्वन्तु। सिंहासनम् आरोढुं सन्नद्धं राजकुमारं वृद्धमन्त्री उपदिष्टवान्। वत्स राजकुमार, गुरुकुले त्वम् आचार्यमुखात् सर्वं श्रुतवान् असि, तथापि कर्तव्यबुद्ध्या किञ्चित् उपदिशामि। शृणु। अधिकारमदः धनमदः च नृपं मार्गभ्रष्टं करोति। अतः त्वं जागरूको भव। स्वार्थसम्पादकाः त्वां परितः भविष्यन्ति, तान् उपायेन निवारय। सज्जनाः अर्हा च पर्णान्तरितफलानि इव दूरे तिष्ठन्ति, तान् अन्विष्य पोषय। अर्हान् पुरस्कुरु, दयान् दण्डय। अधीनेषु नियमपालनविषये कठोरो भव। साहाय्यकरणे मृदुताम् आचर। गुरुजनान् आदरेण पश्य। मुनिजनान् भक्त्या नमस्कुरु। ज्ञानवृद्धान् विनयेन प्रणम। बान्धवान् अनुचिते स्थाने मा प्रतिष्ठापय। अर्हजनान्
उच्चस्थाने नियोजय। पक्षपातं कदापि मा कुरु। उपनिषदः उपदेशान् स्मर। सत्यं वद धर्मं चर। स्वाध्यायं मा परित्यज। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव इति खलु वदन्ति उपनिषदः। अन्यदपि अहं वदामि। राष्ट्रदेवो भव समाजसेवको भव लोकपूजको भव दीनोद्धारको भव इति। सर्वं ज्ञानवन्तं भवन्तम् इतः अपि अधिकं किम् उपदिशामि। सर्वदा कर्तव्यम्। स्मर। प्रजाः पुत्रवत् पालय। विजयी भव दिग्विजयी भव। दीपान्विता भगिनी भवती पठतु। सिंहासनम् आरोहे सन्नद्धं राजकुमारं वृद्धमन्त्री उपदिष्टवान्। वृद्धमन्त्री साकल्येन पठतु। वृद्धमन्त्री उपदिष्टवान्। वत्स राजकुमार गुरुकुले त्वम् आचार्यमुखात् सर्वं श्रुतवान् असि। तथापि कर्तव्यबुद्ध्या किञ्चित् उपदिशामि शृणु। अधिकारमदः धनमदः च नृपं मार्गभ्रष्टं करोति। अतः त्वं जागरूको भव। स्वार्थसम्पादकाः त्वां परितः भविष्यन्ति। तान् अन्विष्य पोषय। अर्हान् पुरस्कुरु। अस्तु। दण्ड्या इतः जयश्री भगिनी। दण्ड्यान् दण्ड्य अधीनेषु दण्डय दण्ड्यान् दण्डय जफला नय दण्डय अधीनेषु नियमपालनविषये कठोरो भव। साहाय्यकरेण मृदुतम आचर। गुरुजनान् आदरेण पश्य। मुनिजनान् भक्त्या नमस्कुरु। ज्ञानवृद्ध्यान् विनयेन प्रणमा। ज्ञानवृद्धान् विनयेन प्रणाम। बान्धवान् अनुचिते स्थाने मा प्रतिष्ठापय। अर्हजनान् उच्चस्थाने नियोजय। पक्षपातं कदापि मा कुरु। पक्षपातं अस्तु अंकिता कदापि मा कुरु।
अंकिता भगिनी। अहं न पश्यामि महोदय। न दृश्यते वा? अहं अन्या न दृश्य अन्याः सर्वाः पश्यन्ति? आं महोदय। आं महोदय दृश्यते। आम् इदानीं दृश्यते। अस्तु अस्तु। आम् पठतु अंकिता भगिनी। उपनिषदः उपदेशान् स्मर, सत्यं वद, धर्मं चर, स्वाध्यायं मा परित्यज, मातृदेवो भव। परित्यज मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, अतिथिदेवो भव इति खलु वदन्ति उपनिषदः। अन्यदपि अहं वदामि, राष्ट्रदेवो भव, समाजसेवको भव, लोकपूजको भव, दीनोद्धारको भव इति। दीनोद्धारक। अस्तु अस्तु। देविका भगिनी। देविका भगिनी श्रूयते? आं महोदय। सर्वं ज्ञातवन्तं भवन्तम् इतः अपि अधिकं किम् उपदिशामि, सर्वदा कर्तव्यं स्मर, प्रजाः पुत्रवत् पालय, विजयी भव, दिग्विजयी भव। अस्तु, अहं पठामि। अद्य अहं पठामि एकैकः प्रश्नं करिष्यन्ति। अहं यथा आकाङ्क्षाप्रश्नान् पृच्छामि तथा भवत्यः अपि अद्य आकाङ्क्षाप्रश्नान् प्रक्ष्यति। ज्ञातवती? आं महोदय। अस्तु तर्हि सिंहासनम् आरोढुं सन्नद्धं राजकुमारं वृद्धमन्त्री उपदिष्टवान्। कीदृशः प्रश्नः भवेत् इति भवत्यः कुर्वन्तु। सिंहासनम् आरूढं संसद्धं राजकुमारं कः उपदिष्टवान्? अस्तु, प्रश्नः कीदृशं भवेत् अहं वदामि। पृष्ठतः आगच्छतु, अर्थात् दक्षिणतः वामदिशि गच्छतु। कुतः? दक्षिणतः वामतः। पाठे प्रायः क्रिया भवति। कुत्र क्रियापदम् अस्ति तत् पश्यतु। सिंहासनम् आरोढुं सन्नद्धं राजकुमारं क्रियापदं किमस्ति? शब्दस्य उपदिष्टवान्। उपदिष्टवान्। उपदिष्टवान् इति क्रियापदम् खलु। उपदिष्टवान् इति क्रियापदम्। क्रिया अस्ति, कर्ता कः उपदिष्टवान्? वृद्धमन्त्री उपदिष्टवान्। कम् उपदिष्टवान्? राजकुमारम् उपदिष्टवान्। वृद्धमन्त्री कम् उपदिष्टवान्? राजकुमारम् उपदिष्टवान्। वृद्धमन्त्री
कीदृशं राजकुमारम् उपदृष्टवान्? सिंहासनम् आरोढुं सन्नद्धं राजकुमारम् उपदृष्टवान्। ज्ञातवती? प्रश्नः कीदृशः भवेत्? आम् महोदय। आदौ कः उपदृष्टवान्? वृद्धमन्त्री वृद्धमन्त्री उपदिष्टवान्। कम् उपदृष्टवान्? राजकुमारम् उपदिष्टवान्। राजकुमारम् उपदृष्टवान्। कीदृशं राजकुमारम्? सिंहासनम् सिंहासनम् आरूढं राजकुमारम् उपदिष्टवान्। राजकुमारम् उपदिष्टवान् वृद्धमन्त्री। नाम यः राजकुमारः सिंहासनम् आरोढुं सिद्धः अस्ति, अर्थात सिंहासने सः उपवेशिष्यति, सिंहासने उपवेशनं करिष्यति, तादृशं राजकुमारं वृद्धमन्त्री किं कृतवान्? उपदिष्टवान्। ज्ञातवती? মানে সিংহাসনে বসার জন্য সন্নদ্ধ সিদ্ধ এইরূপ রাজকুমারকে বৃদ্ধমন্ত্রী উপদেশ করলেন। কি করলেন? উপদেশ করলেন। কি উপদেশ করলেন আমরা দেখব। वत्स राजकुमार गुरुकुले त्वम् आचार्य मुखात् असि। कः श्रुतवान्? सर्वम् उपदेशं श्रुतवान्। श्रुतवान् असि। त्वं श्रुतवान्। कः श्रुतवान्? त्वं श्रुतवान् खलु? त्वं कस्मात् श्रुतवान्? आचार्य मुखात् श्रुतवान्। त्वं कुत्र आचार्य मुखात् सर्वं श्रुतवान्? त्वं गुरुकुले त्वम् आचार्य मुखात् सर्वं श्रुतवान्। अर्थात ये राजकुमार वयं जानीमः अस्माकं संसारे चत्वारः आश्रमाः भवन्ति। ब्रह्मचर्य, गार्हस्थ, वानप्रस्थः, सन्न्यासः खलु इति चत्वारः आश्रमाः भवन्ति न वा? तर्हि ब्रह्मचर्यावस्थायां राजकुमाराः गुरुकुलं गच्छन्ति शास्त्रं पठितुं, शास्त्रं ज्ञातुं, शास्त्रम् अध्येतुं। तर्हि गुरुकुले यदा ते गुरुकुलं गच्छन्ति तदा गुरुकुलस्थाः गुरवः तान् उपदिशन्ति। संसारे वयं कथं भवामः, अस्माकम् आचरणं कीदृशं भवेत्, अस्माकं कर्तव्यानि कार्याणि कानि, तत् सर्वं कः उपदिशति? कः उपदिशति? गुरुः उपदिशति। कः उपदिशति? गुरुः उपदिशति। अतः वृद्धमन्त्री राजकुमारं किं वदति? वत्स राजकुमार, गुरुकुले त्वम् आचार्य मुखात् सर्वं श्रुतवान् असि। हे राजकुमार, गुरुकुले তুমি আচার্যের মুখ থেকে সবকিছুই শুনেছো। ज्ञातवती? अर्थः स्पष्टः अस्ति खलु? हरि ओम्। अर्थः स्पष्टः अस्ति? सन्देहः अस्ति वा? नास्ति महोदय। तथापि कर्तव्यबुद्ध्या किंचित उपदिशामि। किं करोमि?
उपदिशामि। कथम उपदिशामि? कथम उपदिशामि? कथम उपदिशामि? कर्तव्यो बुद्ध्या कर्तव्य उपदिशामि। उपदिशामि अर्थात मम यतः अहम मंत्री अस्मि अतः अहम कर्तव्य बुद्ध्या मम कर्तव्यं भवति उपदेशः। मम कर्तव्यः अस्ति उपदेशः अतः अहम कर्तव्य बुद्ध्या यद्यपि भवान् सर्वं जानाति तथापि अहम कर्तव्य बुद्ध्या किंचित् उपदिशामि। शृणु। शृणु इत्यत्र कर्ता कः? कर्ता कः? शृणु त्वं शृणु। राजकुमार त्वं शृणु। त्वं इति कर्ता खलु। তবু আমি কর্তব্য বুদ্ধিতে কর্তব্য বুদ্ধির কারণে আমি তোমাকে কিছু উপদেশ দিচ্ছি, সেগুলি তুমি শোনো। अधिकारमदः धनमदः च नृपं मार्गभ्रष्टं करोति। अधिकारमदः धनमदः च नृपं मार्गभ्रष्टं करोति। किं करोति? किं करोति? मार्गभ्रष्टं करोति। मार्गभ्रष्टं करोति। कम मार्गभ्रष्टं करोति? नृपं मार्गभ्रष्टं कम करोति। मार्गभ्रष्टं करोति। नृपं मार्गभ्रष्टं करोति। कः नृपं मार्गभ्रष्टं करोति? अधिकारमदः धनमदः नृपं मार्गभ्रष्टं अधिकारमदः धनमदः च। अधिकारस्य गौरवम्। अहं राजा अस्मि। सर्वाः क्षमताः मम हस्ते अस्ति इति मदः अहंकारः। धनमदः धनस्य मदः अहंकारः किं करोति? नृपं मार्गभ्रष्टं करोति। यः राजा भवति सः प्रजापालकः भवति। प्रजापालनं तस्य कर्तव्यमस्ति। परन्तु केचन राजानः किं कुर्वन्ति? केचन नृपाः किं कुर्वन्ति? मार्गभ्रष्टाः भवन्ति। कस्मात् भवति? धनकारणात्, धनस्य अहंकारकारणात्, अधिकारस्य च अहंकारकारणात् मार्गभ्रष्टाः भवन्ति। अतः किमुच्यते? अधिकारमदः धनमदः च नृपं मार्गभ्रष्टं करोति। श्रूयते? हरि ओम्। कथं सर्वे तूष्णीं तिष्ठन्ति? किमपि न उत्तरन्ति कथम्? श्रूयते खलु? श्रूयते। देविका भगिन्याः तु शरीरं सम्यक् नास्ति। आं महोदय। कण्ठे मध्ये शब्दं नास्ति। कण्ठे शब्दः नास्ति। नास्तु। अतः किमुच्यते? अधिकारमदः धनमदः च किं करोति? अधिकारमदः धनमदः च नृपं मार्गभ्रष्टं करोति।
अतः त्वं जागौ रुको भव। त्वं कीदृशो भव? त्वं कीदृशो भव? जागरूको भव। त्वं जागरूको भव। स्वार्थ संपादकाः त्वं परितः भविष्यन्ति। स्वार्थ संपादकाः त्वं परितः भविष्यन्ति। के त्वं परितः भविष्यन्ति? स्वार्थ के त्वं सम्पादकाः सम्पादकाः परितः भविष्यन्ति। परितः भविष्यन्ति। स्वार्थ संपादकः नाम ये स्वार्थं पश्यन्ति, परार्थं न पश्यन्ति। मम धनं, ये केवलं मम मम इति कुर्वन्ति, तेव स्वार्था, तेव स्वार्थपराः। मम धनं, मम पुस्तकं, मम गृहं, मम मार्गः, मम देशः, मम राज्यं, मम विद्यालयः, एवं ये स्वार्थ संपादकाः केचन सन्ति त्वां परितः भविष्यन्ति। जे केवल নিজের আখেরটাকে গোছাতে চাইবে তারা তোমার চারিদিকে থাকবে। স্বার্থ সম্পাদকাः त्वां परितः भविष्यन्ति तान् उपायेन निवारय। कि तान् कथं निवारय? तान् उपायेन निवारय। येन निवारय नाम उपायेन निवारय। अस्य अर्थः किम्? स्वार्थ सम्पादकान् केन स्वार्थ सम्पादकान् उपायेन निवारय। स्वार्थ संपादकान् उपायेन निवारय। अर्थात उपायेन नाम उपायेन नाम কেউ তোমার থেকে জানছো যে তোমার থেকে স্বার্থ নিতে চাইছে, আমি ওই দূরে যাও দূরে যাও দূরে যাও সরে যাও এ করে যাও, এই রূপ করে নিবারণ করলে হবে না। উপায়েন একটা ছলনার দ্বারা, একটা কিছু যুক্তির দ্বারা এমন করতে হবে যাতে কি বলে না, একটা প্রবাদ আছে, লাঠিও ভাঙবে না সাপেও মরবে, এইরূপ ব্যাপার। ঠিক আছে, সেইরূপ মানুষদেরকে উপায়েন নিবারয়া, সেইরূপ অর্থাৎ এইরূপ আর কি, মানে তুমি তাদেরকে আস্তে আস্তে করে তাদের থেকে এড়িয়ে এড়িয়ে যাও। উপায়েন নিবারয়া। সজ্জনাः अर्हाः च पर्णान्तरित फलानि इव दूरे तिष्ठन्ति। के दूरे तिष्ठन्ति? के दूरे तिष्ठन्ति? सज्जनाः अर्हाः दूरे तिष्ठन्ति। सज्जनाः अर्हाः च दूरे तिष्ठन्ति। खलु? कीदृशं कथम इव दूरे तिष्ठन्ति? पर्णान्तरित फलानि इव दूरे तिष्ठन्ति। पर्णान्तरित फलानि इव दूरे तिष्ठन्ति। यथा पर्णस्य अन्तः फलानि भवन्ति चेत् वयं तत् द्रष्टुं न शक्नुमः खलु। पर्णस्य वृक्षे यदा फलानि भवन्ति यथा चिन्तयन्तु आम्रवृक्षः अस्ति, आम्रस्य किम् अस्ति? वर्णः हरितवर्णः अस्ति खलु आम्रस्य। पर्णस्यापि हरितवर्णः अस्ति। यदि पर्णस्य अन्तः भवति चेत् कदाचित् वयं ज्ञातुं न शक्नुमः, द्रष्टुं न शक्नुमः। अतः ये सज्जनाः, ये शक्ताः, যারা নিঃস্বার্থপর সজ্জন ব্যক্তি, যারা ক্ষমতাশীল ব্যক্তি, তারা পর্ণান্তরিত ফলানি ইব দূরে তিষ্ঠন্তি, পাতার মধ্যে থাকা ফলেদের মতো দূরে থাকে। ইব দূরে তিষ্ঠন্তি।
तान अन्विष्य पोषय। कान पोषय? सज्जनान कान पोषय। हाँ, सज्जनान सज्जनान अर्हान् च अर्हान् अन्निष्य पोषय। पोषय। हाँ, अर्हान् पुरस्कुरु। कान पुरस्कुरु? अर्हान् पुरस्कुरु। যোগ্যদেরকে তুমি পুরস্কার দাও, যোগ্যদেরকে তুমি স্থান দাও। दंड्यान दंडय, दंड्यान दंडय। कान दंडय? दंड्यान दंडय। अर्थात यह दंडस्य योग्यः अस्ति तम योग्यम दंडय। अर्थात जे मूल दोषी, जे दंडेर योग्य, जार शास्ति हवा दरकार, ताके तुमी की करो? शास्ति दाओ। अधीनेषु नियम पालन विषये कठोरो भव। केषु केषु कठोरो भव? अधीनेषु कठोरो भव। अधीनेषु कठोरो भव। अधीनेषु कठोरो भव। अधीनेषु कस्मिन् विषये कठोरो भव? नियम पालन विषये कठोरो भव। नियम पालन विषये कठोरो भव। अधीनेषु नियम पालन विषये कठोरो भव। अर्थात ये याः प्रजाः भवत अधीनाः भवन्ति, ताः प्रजाः सर्वदा यथा भवतः नियमान् पालयन्ति तत् विषये भवान् सर्वदा जागरूको भव। भवान् सर्वदा पश्यतु। ताः प्रजाः सर्वाः भवतः नियमान् पालयति न वा। ज्ञातम्? अर्थः स्पष्टः अस्ति? अर्थात তোমার যে অধীনে থাকে যারা প্রজারা, তারা তোমার নিয়ম মেনে চলছে কিনা, তোমার তোমার রাজ্যের যে নিয়ম ওরা সকলে পালন করছে কিনা, সেই বিষয়ে তুমি জাগরুক হও। বুঝতে পেরেছো? ज्ञातम्? हरि ओम। ज्ञायते महोदय। अस्तु, अनन्तरं किमुच्यते? साहाय्यकरणे मृदुताम् आचर। मृदुताम् आचर। कस्मिन् विषये मृदुताम् आचर? साहाय्यकरण विषये मृदुताम् आचर। साहाय्यकरण विषये मृदुताम् आचर। मृदुताम् पालय। मृदु भव। साहाय्यकरणे केचन भवन्ति अहङ्कारं स्थापयति। अहङ्कारे फेसबुक मध्ये, व्हाट्सएप मध्ये, इंस्टा मध्ये सर्वत्र स्थापयति। अहमस्मि साहाय्यं कर्तुं अपि साहाय्यं कृतं भवेत्। कीदृशं भवेत्? खलु?
श्रूयते न वा? हरि ओम। हरि ओम, श्रूयते? महोदय श्रूयते। अस्तु। गुरुजनान् आदरेण पश्य। कान् आदरेण पश्य? गुरुजनान् आदरेण पश्य। गुरुजनान् आदरेण पश्य। मुनिजनान् भक्त्या नमस्कुरु। कान् भक्त्या नमस्कुरु? मुनिजनान् मुनिजनान् भक्त्या भक्त्या नमस्कुरु। नमस्कुरु। मुनिजनान् भक्त्या नमस्कुरु। विनयेन प्रणम। कान् विनयेन प्रणम? ज्ञानवृद्ध्यान् विनयेन प्रणम। प्रणम। ज्ञानवृद्धान् विनयेन प्रणम। अस्ति अर्थे सन्देहः अस्ति वा? न सन्देहः नास्ति। अर्थे सन्देहः नास्ति। सम्यक्, साधु। बान्धवान् अनुचिते स्थाने मा प्रतिष्ठापय। कान् मा प्रतिष्ठापय? बान्धवान् मा प्रतिष्ठापय। बान्धवान् कुत्र मा प्रतिष्ठापय? अनुचिते स्थाने मा प्रतिष्ठापय। मा प्रतिष्ठापय। बान्धवान् अनुचिते स्थाने मा प्रतिष्ठापय। अर्थः स्पष्टः अस्ति? क्लेशः अस्ति वा? क्लेशः नास्ति। क्लेशः नास्ति। अर्हजनान् प्रतिष्ठापय মানে যাওয়া উচিত নয়? হ্যাঁ, দেওয়া উচিত। মা প্রতিষ্ঠাপয়। অনুচিত স্থানে মা প্রতিষ্ঠা। মা মানে হচ্ছে না। হ্যাঁ, যে অনুচিত জায়গায় যাওয়া উচিত নয়। দেওয়া উচিত নয়। বন্ধুদেরকে কখনোই অনুচিত জায়গায় রাখা উচিত নয়। अर्हजनान् उच्चस्थाने नियोजय। अर्हजनान् कान् उच्चस्थाने नियोजय? अर्हजनान् उच्चस्थाने नियोजय। खलु स्पष्टः अस्ति? अर्थः स्पष्टः अस्ति? अर्हजनान् মানে ঋষি তো? না, अर्हजनान् মানে হচ্ছে যোগ্য ব্যক্তি। যারা যোগ্য ব্যক্তি, যোগ্যদেরকে উচ্চ স্থানে রাখো। अर्हजनान् उच्च स्थाने नियोजय। पक्षपातं कदापि मा कुरु। किं कदापि मा कुरु? पक्षपातं मा कुरु। पक्षपातं कदापि मा कुरु। उपनिषदः उपदेशान् स्मर। कस्य उपदेशान् स्मर? कस्याः? उपनिषदः उपदेशान् स्मर। उपनिषदः उपदेशान् स्मर। कः उपदेशः वदति? उपनिषदः सत्यं वद, धर्मं चर, स्वाध्यायं मा परित्यज, मातृदेवो भव, पितृदेवो भव, आचार्य देवो भव, अतिथि देवो भव इति खलु वदन्ति उपनिषदः। अर्थः स्पष्टः अस्ति? उपनिषदः किं वदन्ति? उपनिषदः किं वदन्ति? सत्यं वद, धर्मं चर, अतिथि देव भव इति वदन्ति उपनिषदः।
अर्थः स्पष्टः अस्ति। सत्यं सर्वदा वदन्तु, धर्मम् आचरतु, स्वाध्यायं मा त्यजतु, स्वाध्यायं न त्यजतु, अर्थात सर्वदा स्वाध्यायं करोतु। मातृदेवो भव, मातृषु मातरि पितरि आचार्ये अतिथौ च अतिथेषु च देववत् आचरणं कुरु। देववत् सर्वान् देववत् पूजय। अर्थः स्पष्टः अस्ति। आं महोदय। अन्यदपि अहं वदामि, अहम् अन्यदपि उपदिशामि। कः उपदेशः? राष्ट्रदेवो भव, राष्ट्रं देववत् पूजय इत्यर्थः। समाजसेवको भव, समाजस्य सेवको भव। लोकपूजको भव, लोकस्य अस्य लोकस्य पूजको भव। दीनोद्धारको भव, दीनस्य उद्धारकः भव। दीनः नाम द्रस्य दरिद्रः। दीनः नाम दरिद्रः, अर्थात दरिद्रान् उद्धर। खलु? अर्थः स्पष्टः अस्ति। आं महोदय। तथा किमस्ति? सर्वं ज्ञातवन्तं भवन्तम् इतः अपि अधिकं किम् उपदिशामि। सर्वं ज्ञातवन्तम, তুমি তো আর সমস্ত কিছুই জানো, এর থেকে আমি আর বেশি কি উপদেশ দেব। अधिकं किम् उपदिशामि, सर्वदा कर्तव्यं स्मर। किं स्मर सर्वदा? अस्माभिः सर्वदा किं स्मर्तव्यं? सर्वदा कर्तव्यं स्मर। कर्तव्यं स्मर। सर्वैः सर्वदा चिन्तनीयम्, अहं कस्मिन् पदे अस्मि, मम स्थानं कुत्र अस्ति, तत् स्थानं सर्वदा सर्वैः रक्षणीयम्। यः विस्मरति तस्य क्षलनं भवति, तस्य नाशः भवति। सर्वदा संसारे सर्वदा एतद् अस्माभिः सर्वदा चिन्तनीयम्। इति शास्त्रस्य उपदेशः अस्ति, नाम अस्माकमेव उपदेशः। अयम् उपदेशः, यः पाठः वयमद्य पठितवन्तः, यं पाठं वयमद्य पठितवन्तः, सः पाठः वस्तुतस्तु अस्मान् उपदिशति। अयं पाठः अस्मान् उपदिशति। अस्माकं जीवनस्य जीवने सर्व अस्य सम्पूर्णस्य पाठस्य आशयः एकत्र एव एकस्मिन् एव वाक्ये अस्ति, सर्वदा कर्तव्यं स्मर। त्वं सर्वदा कर्तव्यं स्मर। तव कर्तव्यं किम् अस्ति? भवान् छात्रः अस्ति तर्हि निष्ठया पठतु, स्वाध्यायं करोतु। यदि भवान् संसारी अस्ति तर्हि निष्ठया संसारधर्मं पालयतु। भवान् कुत्रचित् कर्म करोति तर्हि तत्र निष्ठया कर्म करोतु। कुत्रचित् भवान् कस्मिंश्चित् पदे अधीनः अस्ति तर्हि तस्य पदस्य रक्षणम् अस्माभिः सदा कर्तव्यम्। सदा, अतः किम् उच्यते? सदा कर्तव्यं स्मर। सम्पूर्णस्य पाठस्य अयमेव आशयः, कर्तव्यं स्मर, सर्वदा कर्तव्यं स्मर। प्रजाः पुत्रवत् पालय। काः पुत्रवत् पालय? प्रजाः पुत्रवत् पालय। विजयी भव, दिग्विजयी भव। अर्थः स्पष्टः अस्ति। आं महोदय। सन्देहः अस्ति वा कुत्रापि? सन्देहः नास्ति। सन्देहः नास्ति। सम्यक्। इतोपि कोऽपि प्रश्नः अस्ति? प्रश्नः, संशयः?
हरि ओम श्रूयते? आं महोदय श्रूयते। तर्हि एतावत् वर्गेषु वयं यान् पाठान् पठितवन्तः, तेषां पाठानां किञ्चित् स्मरणं भवत्यः कुर्वन्तु, तान् पाठान् किञ्चित् पश्यन्तु, ततः आकाङ्क्षाप्रश्नान् भवत्यः लिखन्तु। तेन किं भविष्यति? भवतीनां सर्वासां लेखनकौशलं वर्धिष्यते। देविका भगिनी एकं मन्त्रं पृष्टवती खलु, तस्य अर्थः कः? देविका भगिनी श्रूयते वा? आं महोदय। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा मृतं गमय। हलो, आम्। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा मृतं गमय। शांति शांति ओम। ओम शांति शांति शांति। असतः नाम किम्? असतः असत् नाम अत्र अयं मन्त्रः बृहदारण्यकोपनिषदि अस्ति। वस्तुतस्तु अस्य मन्त्रस्य पाठः सोमयागे यजमानेन क्रियते। सोमयागः यदा भवति तदा यजमानः सोमयागे इमं मन्त्रं पठति। सोमयागकाले सा वदति असतो मा सद्गमय। असतः असत् नाम मिथ्या। वस्तुतस्तु वेदान्ते वेदान्तदर्शनस्य एव अत्र वचनमस्ति। असतः यत् सद् न असतः नाम मिथ्यायाः सत्यस्य मार्गे मां नय, मां प्रापय, सत्यमार्गं मां प्रापय। असतः सत् गमय, गमयतु, सत् प्रापयतु। अतः अहम् इदं जगदस्ति अनित्यं, जगति दुःखमस्ति, कष्टमस्ति, अस्ति न वा? देविका भगिनी, आम् महोदय। जगति दुःखं कष्टमस्ति न वा? अस्ति वा नास्ति वा? भवत्याः ज्वरः अस्ति, सोऽपि एकः कष्ट, तदपि एकं कष्टं न वा? कष्टं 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 खलु, पीडा भवति, औषधं सेवते, पुनः किं भविष्यति? पुनः रोगस्य निवारणं भविष्यति। पुनः मासद्वयानन्तरं, एकवर्षानन्तरं पुनः ज्वरः आगच्छति न वा? आमाम् आगच्छति। ज्वरः आगच्छति, पुनः तदेव कष्टं पुनः आवर्तते। अतः असतो मा सद्गमय। असतः मिथ्यायाः सत् अर्थात् सद् ब्रह्म प्रापयतु। ब्रह्म एव सद्वस्तु, तं प्रापयतु। तमसो मा ज्योतिर्गमय। ज्योतिः स्वरूपः भवति ब्रह्म। ज्योतिस्वरूपं कस्य भवति? ब्रह्मणः। इदं जगत् तमः नाम अन्धकारः। अन्धकारः नाम अज्ञानम्। अन्धकारः नाम
अज्ञानम् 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 अज्ञानात् ज्ञानं प्रापयतु ज्योतिः ज्योतिस्वरूपं भवति चेतनस्वरूपमस्ति अस्माकं ब्रह्म ज्योतिस्वरूपम् अतः तमसो मा नाम अत्र मा इति न इत्यर्थे नास्ति न इत्यर्थे नास्ति अस्मत् शब्दं भवत्यः पठितवन्तः अस्मत् शब्दरूपं पठितवन्तः खलु पठितवत्यः खलु भवत्यः अहम् आवां वयं मां मा मां मा आवां नौ अस्मान् नः इति भवति खलु तर्हि मां मा नाम अमके माम् इत्यर्थः ज्ञातवती असतः मां सत् गमय गमय नाम प्रापय गच्छति गमयति गच्छति नाम यदा स्वयं गच्छति गमयति नाम यः प्रापयति खलु तर्हि यजमानः सोमयागे किं करोति स यदा होमं करोति तदा सः यजमानः पठति ये सोम भवान् माम् असतः सत् प्रापय त्वं प्रापय अर्थः स्पष्टः अस्ति तमसो मा ज्योतिर्गमय मृत्योः माम् अमृतं प्रापय अमृतं नाम शाश्वतं नित्यम् इत्यर्थः मृत्यु नाम अनित्यः अर्थात् अनित्यात् नित्यं प्रापयतु अनित्यं भवति इदं जगत् नित्यं भवति ब्रह्म अनित्यं किमस्ति जगत् अनित्यम् इदं जगत् अनित्यमस्ति वेदान्ते अस्य उपरि महान् विचारः अस्ति अहं तु वेदान्ती नास्मि तथा वेदान्ते किं स्वीक्रियते जगत् मिथ्यात्वं स्वीक्रियते खलु अस्य जगतः अस्तित्वं नास्ति एव यथा वयं यदा स्वप्नं पश्यामः स्वप्ने यदा वयं भवामः तदा यद् जगत् पश्यामः तद् जगत् अस्माकं स्वप्ने नाम किं भवति तत्र सत्यं भाति न वा रियल् मन्यते न वा स्वप्ने जगत् आगच्छति परन्तु यदा अस्माकं नेत्रभङ्गः भवति तदा किं ज्ञायते अहो किमासीत् एषः स्वप्नः आसीत् तदानीं तत् सर्वं नश्यति न वा तथैव अज्ञानवशात् अविद्यावशात् इदं जगत् अस्माकं सत्यं भाति परन्तु वस्तुतस्तु इदं जगत् किम् अस्ति जगतः अस्तित्वं नास्ति मिथ्या वस्तुतस्तु जगति यत् सर्वं पश्यामः सर्वमेव ब्रह्मणः स्वरूपम् अस्ति तद् ज्ञातुम् अस्माकं अज्ञानस्य आवरणम् अस्माकम् उपरि अस्ति अज्ञानस्य आवरणं गच्छति चेत् सतः ब्रह्मणः प्राप्तिर्भवति अस्माकं ब्रह्म ज्ञातुं शक्यते ज्ञायते वस्तुतस्तु अल्टिमेट् चेतनस्वरूपं ज्ञानस्वरूपं नाम नित्यस्वरूपमस्ति ब्रह्म एव नित्यम् अन्यत् सर्वम् अनित्यम् यत् किमपि पश्यामः जगति ब्रह्म विहाय सर्वम् अनित्यम् अतः ब्रह्म एव सत् अन्यत् सर्वं सत् अतः किमुच्यते यत् अस्य आशय मन्त्रस्य आशयः अज्ञानात् ज्ञानं प्रति नय इत्यर्थः আমার অজ্ঞান থেকে আমাকে আমার অজ্ঞান আবরণ দূর করে জ্ঞান প্রাপ্তি করাও ज्ञातम् आं महोदय अर्थः स्पष्टः अस्ति स्पष्ट सम्यक् रूपेण स्पष्टमस्ति ये नाम अस्य मन्त्रस्य उपरि वेदान्तादिषु महान् विचारः वर्तते इतोपि स्पष्टं वक्तुं शक्नोति तत्र शुभदीप महोदय अस्ति खलु शुभदीप महोदय पाठयति अस्तु सो इतोपि स्पष्टं वक्तुं शक्नोति यतोहि
सः वेदान्ते विशिष्टः विद्वान् अस्ति। अस्तु स इतोपि स्पष्टं वक्तुं शक्नोति। प्रायः सर्वत्र अस्य शान्तिमन्त्रस्य पाठः भवति, बहुत्र भवति न वा? अस्तु अस्य शान्तिमन्त्रस्य पाठः बहुत्र भवति। शान्तिमन्त्राणां पाठं कुर्वन्तु, भवत्याः गृहे उपकाराय भविष्यति। किं किं मन्त्रं महोदय? केचन विशिष्टाः मन्त्राः सन्ति, मम पार्श्वे अस्ति, कदाचित् अहं प्रेषयिष्यामि। अस्तु महोदय, अस्तु प्रेषयतु। शान्तिमन्त्राणां सङ्ग्रहः अस्ति। अस्तु महोदय, पठामि। पुनः कदाचित् यदि भवत्यः बेलूरुमठम् आगच्छन्ति तर्हि अत्र एकं पुस्तकमस्ति, मन्त्रपुष्पम् इति पुस्तकमस्ति। मन्त्रपुष्पम्, तस्मिन् पुस्तके शान्तिमन्त्राणां सङ्कलनम् अस्ति। बहु सम्यक् पुस्तकं, बहु सुन्दरं पुस्तकमस्ति तत्। बहूनां वेदमन्त्राणां शान्तिमन्त्राणां सङ्कलनं तत्र अस्ति। बहूनाम् उक्तानां तत्र अस्ति। तर्हि मम एकः वर्गः अवशिष्टः अस्ति। शुभदीपा महोदयानां कति वर्गाः अवशिष्टाः सन्ति? तत् न जानामि महोदय। न जानाति? अस्तु, परस्मिन् वर्गे नाम अहं किमपि न पाठयिष्यामि। भवतीनां यत्र कुत्रचित् संस्कृते संशयः अस्ति चेत् तद् दृष्ट्वा आगच्छतु, अभ्यासपुस्तिकायां विलिख्य आगच्छतु। तत्र सर्वेषां संशयानां परिष्कारः भविष्यति। ज्ञातवती? अस्तु महोदय। महोदय यत्र कुत्रचित् अहं यद्यत् पाठितवान् अथवा अन्ये महोदयाः यान् विषयान् पाठितवन्तः, तत्र यदि कुत्रापि सन्देहः अस्ति चेत् आगच्छतु, पृच्छतु, वयं चर्चां कुर्मः। ओके महाराज, I will try. अस्तु, महाराजा वदति सेप्टेम्बर् मासस्य प्रथमसप्ताहं यावत् वर्गं स्वीकर्तुं शक्नुमः। तर्हि अहम् इतोपि कांश्चन विशिष्टान् विषयान् पाठयामि। तर्हि आगामिनि सप्ताहेपि अस्माकं पाठः भविष्यति। अस्तु महोदय, बहु समीचीनं भविष्यति। कांश्चन संस्कृते नाम संस्कृते सम्भाषणं कर्तुं ये विषयाः नाम तत्र ये विषयाः तत्र अपेक्षन्ते, तान् विषयान् आश्रित्य अहं किञ्चित् चर्चां करिष्यामि। पठिष्यामः वयं किञ्चित् इतोपि। अहम् इतोपि यदि कथां प्राप्नोमि ततः किञ्चित् पठिष्यामः वयं। पुनः भवतीनां यदि कुत्रापि सन्देहः भवति चेदपि भवत्याः प्रष्टुमर्हन्ति, चिन्ता नास्ति।
हम्म हम्म तर्हि अद्य वयं परस्मिन् वर्गे वयं कांश्चन सुभाषितश्लोकान् पठिष्यामः। कांश्चन सुभाषितश्लोकान् पठिष्यामः खलु। आं महोदय। इदानीम् अस्माकं हस्ते अर्धहोराः सन्ति खलु। वर्गस्य अर्धहोराः सन्ति, अवशिष्टाः सन्तु खलु। 9 अस्माकं वर्गः समाप्यते। तर्हि भवत्यः कति सन्ति अद्य? 5 खलु। 5 सन्ति। भवतीनां सर्वासां कृते अहं 5 निमेषान् दास्यामि। 5 निमेषेषु एकम् आशुभाषणं भविष्यति। किं भविष्यति? किं भविष्यति? आशुभाषणं। किम्? आशुभाषणं नाम तात्क्षणिकसम्भाषणं। तात्क्षणिकसम्भाषणं भविष्यति। अहम् एकं विषयं वदिष्यामि। अहम् एकं विषयं वदिष्यामि। तं विषयम् आश्रित्य तात्क्षणिकं सम्भाषणं कर्तव्यं। तद् विषयम् आश्रित्य किञ्चित् वक्तव्यमस्ति। तात्क्षणिकसम्भाषणं भविष्यति अस्माकं मध्ये। इदानीमेव भविष्यति। आदौ कः करिष्यति? का करिष्यति? अहं करिष्यामि। भवती करिष्यति खलु। आम्। अस्तु, तात्क्षणिकं सम्भाषणं वदतु। पुस्तकं। पुस्तकं मम प्रियबान्धवः। यदा अहं चित्तविनोदनं करिष्यामि तदा अहं पुस्तकं पाठयामि। पुस्तकेन अहं सर्वं विषयं एकं न श्रूयते महोदय। न श्रूयते वा? इदानीं श्रूयते? इदानीं श्रूयते। श्रूयते खलु। पूर्वं भवती यद् उक्तवती तस्य एकवारं बङ्गभाषया वदतु। तस्य आशयं वदतु। अस्तु। বই আমার পরম বন্ধু। পুস্তকম মম পরম বান্ধবः। আমি যখন চিত্ত বিনোদন করি তখন বই পড়ি। यदा अहं चित्तविनोदनं करोमि तदा अहं पुस्तकं पठामि। पुस्तकेर থেকে আমি एवं करोतु। अहं यदा चित्तविनोदनं वाञ्छामि तदा अहं पुस्तकं पठामि। यदा अहं चित्तविनोदनं वाञ्छामि तदा अहं पुस्तकं पठामि। বই পড়ে আমি সব বিষয় জানতে পারি। পুস্তকেন अहं सर्वं विषयं ज्ञातवती। सर्वं विषयं ज्ञातवती। বই পড়ে আমি সব বিষয় জানতে পেরেছি। যখন আমার মন খারাপ থাকে, यदा अहं दुःखी भवामि
তখন হুম বই আমার মন ভালো করে দেয়। তদা পুস্তকম হুম মম মাম তদা পুস্তকম মাম সুখী করি कारयिष्यति। कारयति। यदा अहम यदा अहम दुःखम अनुभवामि यदा यदा अहम दुःखम दुःखं अनुभवामि भवामि तदा तदा पुस्तकं मम मनसि आह्लादं जनयति इति करोतु। सम्यक् अस्ति न वा? आम् यदा आम् अहं दुःखम् अनुभवामि यदा पुस्तकं अहं तदा मम मनसि यदा यदा अहं दुःखम् अनुभवामि तदा पुस्तकं मम मनसि आह्लादं जनयति। अस्तु, बहु सम्यक्। सुमुक्ति अस्ति भवती। जयस् इदानीम् इतः कः वदिष्यति? वस्तुस्तु भवतीनां वर्गे मम एका समस्या अस्ति। कोऽपि नास्ति, सर्वाः काः सन्ति। अतः आम् मध्ये सर्वाभिः वक्तव्यमस्ति। वदतु। भवत्याः विषयः अस्ति दूरवाणी। आदौ वाक्यं वङ्गभाषया वदतु, अनन्तरं तस्य ट्रान्स्लेशन् भवतु। श्रूयते? दूरवाणी। न श्रूयते दीपान्विता भगिनी, न श्रूयते। भगिनी न श्रूयते। एकवारं भवती लेफ्ट भवतु, लेफ्ट करोतु तं गच्छतु। इमं विषयमाश्रित्य अन्या कापि वक्तुम् इच्छति? हरि ओम्। दीपान्विता आगतवती अस्ति। दीपान्विता श्रूयते? दीपान्विता भगिनी, अस्तु वदतु, इदानीं वदतु। दूरवाणी, भवत्याः विषयवाणी।
हम्म, वदतु। अस्तु, भवती किञ्चित् चिन्तयतु। अहम् एकं विषयान्तरं ददामि। विषयः पुस्तिका, एक्सैस् अभ्यास पुस्तिका। चिन्तयतु, चिन्तयतु, अनन्तरम् अहं शृणोमि। दूरवाणी वक्तुमिच्छति? श्रेया भगिनी, भवती दूरवाणी দিয়ে বলতে চেষ্টা করবো যে আমরা दूरवाणी দেখি এটা चित्राणि न वयं दूरवाण्यां चित्राणि पश्यामः। सही। नश्यते न श्रूयते महोदय।
हरि ओम श्रूयते? श्रूयते खलु? हाँ, श्रेया भगिनी वदतु। টিভিতে ছবি দেখি তো পাইলাম। টিভিতে ছবি দেখো? আচ্ছা, ও দূরদর্শন না, না দূরবাণী। আচ্ছা, দূরবাণী। দূরবাণী, দূরবাণীতে বন্ধুদের সঙ্গে কথা বলি। তাহলে वयं मित्रैः वदामः न वयं दूरवाण्यां वदामः मित्रैः सह वदामः, वार्तालापं कुर्मः। अच्छा, वार्तालापं कुर्मः। वयं दूरवाण्या मित्रैः सह वार्तालापं कुर्मः। अस्तु, आम्, अनन्तरं मोबाइल फोन से কি বলবো? मोबाइले বা दूरवाणी অথবা दूरभाषा। মোবাইলকেও দূরবাণী বলবো? হ্যাঁ, মোবাইলকেই দূরবাণী বলা হয় তো, অথবা চলো ভাষা বলা হয়। আচ্ছা, এমনি ফোনকেও তো দূরবাণী বলে। হ্যাঁ হ্যাঁ, ওই একই, মোবাইল আর এমনি ফোন। আচ্ছা, না যদি বলতে চাই যে আগে এমনি দূরবাণী ছিল, এখন ভ্রাম্যমান দূরবাণী মানে এরকম হয়েছে, মানে এখন মোবাইল। না, ওইরূপ কিছু বলার দরকার। দূরবাণী মানে ওই সামান্যই ফোন ইত্যাদি। वदतु तदनन्तरं झटि वक्तव्यम्। এটা দরকারি জিনিস, কি করে বলবো? এটা দরকারি জিনিস। दूरवाणी आवश्यकं वस्तु। दूरवाणी आवश्यकं वस्तु। आवश्यकं वस्तु अथवा आवश्यकेषु वस्तुषु अथवा प्रयोजनीयेषु वस्तुषु अथवा आवश्यकेषु वस्तुषु अन्यतमा दूरवाणी। आवश्यकेषु वस्तुषु अन्यतमा दूरवाणी। अन्यतमा दूरवाणी। अन्यतमा दूरवाणी। अनन्तरं বিভিন্ন দেশের অন্যান্য দূরে যারা আছে তাদের সঙ্গে
কথা বলতে পারি খুব সহজে। মানে দূরে যারা থাকে তাদের সঙ্গে আমরা সহজে কথা বলতে পারি, তাই তো? হ্যাঁ আচ্ছা আচ্ছা। দূরবাণ্যা দূরবাণ্যা दूरस्थितैः जनैः सह वयं सहजतया वार्तालापं कर्तुं शक्नुमः। दूरवाण्या दूरस्थितैः जनैः सह वयं सहजतया वार्तालापं कर्तुं शक्नुमः। दूरवाणी दूरस्थैः जनैः सह वयं वार्तालापं कर्तुं शक्नुमः। अस्तु, वयं साधु, शोभनम्। अस्तु, शोभनम्। उत्तमः प्रयासः अस्ति, इतोपि यत्नः कर्तव्यः अस्ति। बहु सम्यक्, उत्तमम्। जयश्री भगिनी। आं महोदय। भवत्याः विषयः अस्ति, भवत्याः विषयः वर्गः। वर्गः वर्गः মানে ক্লাস, শ্রেণী, শ্রেণীকক্ষ, তাই তো? কি বলবো প্রথমটা? মানে সমস্ত শিক্ষা প্রতিষ্ঠানে একটা নির্দিষ্ট নিয়মে বর্গ শুরু হয়। সর্বেষু শিক্ষা প্রতিষ্ঠানেষু নির্দিষ্ট কালে বর্গাः আরম্ভো ভবन्ति। यथासमयं वर्गाः आरभन्ते। आरभ्यते। सर्वेषु सर्वे शिक्षा प्रतिष्ठानेषु यथासमये বর্গ ছাত্রছাত্রীদের পঠন পাঠনের বিষয়ে অত্যন্ত আবশ্যিক, মানে অত্যন্ত প্রয়োজনীয়। বর্গাः কিম মহোদয়? न श्रूयते महोदय। न श्रूयते, स्पष्टरूपेण न श्रूयते। इदानीमपि न श्रूयते। हेलो, आं महोदय। বর্গ স্পষ্টরূপেণ ন শ্রূয়তে। বর্গ ছাত্রছাত্রীদের পঠন পাঠনের জন্য অত্যন্ত আবশ্যিক। বর্গাः
छात्राणां सकाशे पठनाय মানে জ্ঞানার্জনায় অতীব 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 আবশ্যিকাः। श्रूयते? न श्रूयते, इदानीं श्रूयते परन्तु आं महोदय। वदतु। हरि ओम्। आं महोदय। বর্গে শিক্ষকেরা ছাত্রদের বিভিন্ন বিষয়ে উপদেশ দিয়ে থাকেন। বর্গে শিক্ষকাः ছাত্রদেরকে বিভিন্ন বিষয়ে উপদেশন দদাতি, বিভিন্ন বিষয়ে উপদেশ দান করেন। उपदेशन्ते। आं महोदय। वर्गे शिक्षकाः छात्रेभ्यः विषयान् उपदिशन्ति। इदानीमपि न श्रूयते वा? इदानीं श्रूयते। अस्तु, अंकिता भगिनी। अंकिता भगिनी। आं महोदय। भवत्याः विषयः अस्ति जलम्। दैनन्दिन जीवने जलस्य प्रयोजनम् अस्ति। जलस्य प्रयोजनम् अस्ति। अस्तु। जलं विना कोऽपि क्षणमपि न तिष्ठति। न श्रूयते महोदय। जलं विना कोऽपि न जीवति। अच्छा, आं महोदय। यतोहि जीवामि अहं न श्रूयते महोदय। अस्तु, अनन्तरं वदतु।
गृहकार्यकरणाय जलस्य प्रयोजनीयता अस्ति।